नमस्कार। ईपीजी पाठशालायां विश्वकर्मप्रकाश इत्याख्ये षोडशे पत्रे द्वितीये पाठ्यांशे भवतः स्वागतम्। अस्मिन् द्वितीये पाठ्यांशे वास्तुपुरुषोत्पत्तिं, भूः प्राशस्त्याप्राशस्त्यनिर्णयं, गृहनिर्माणाय गृहारम्भाय वा शुभाशुभकालं दिशं च पठिष्यति। यथा व्याकरणशास्त्रे शब्दब्रह्म, साहित्यशास्त्रे रसब्रह्म, संगीतशास्त्रे नादब्रह्म कल्प्यते, तथैव वास्तुशास्त्रे वास्तुब्रह्म, वास्तुदेवः, वास्तुपुरुषो वा उररीक्रियते। कस्यचिदपि वास्तुनः निर्माणात् प्राक् तस्य वास्तुपुरुषस्य पूजनं प्रमुखं कृत्यम् आमनन्ति भारतीयवास्तुशास्त्रविदः। यतो हि वास्तुब्रह्मणः पुरुषरूपेण उद्भावना क्रियते, अतः तस्य उत्पत्तिप्रसङ्गः वास्तुशास्त्रीयविषयाणाम् आदिमः विषयः भवति। तथैव अत्रापि आदौ वास्तुपुरुषोत्पत्तिः पठ्यते। वास्तुनिर्माणाय आदौ भूमिः अपेक्षते खलु। सा भूमिः मत्कृते अथवा कस्यचिदपि गृहकर्तुः कृते शुभा वर्तते वा न वा इत्यस्य ज्ञानं कथं स्यात्? वस्तुतः कस्याश्चिदपि भूमेः आकृति, गन्ध, वर्ण इत्यादि गुणाः भवन्ति, यानाश्रित्यैव तस्य निर्णयं कर्तुं शक्यते यत् सा भूमिः मत्कृते शुभा वर्तते वा न वा। तथा अनन्तरं या भूमिः अस्माभिः चिता, तस्यां भुवि कदा गृहनिर्माणम् आरम्भणीयम् इति अयं कश्चन महत्त्वपूर्णः विषयः। अतः तस्य विषयस्यापि ज्ञानम् अस्मिन्नेव पाठ्यांशे अस्माभिः क्रियते। तदर्थं केचन विशिष्टाः तिथि, नक्षत्र, वारादि कालविशेषाः भवन्ति। तेषां ज्ञानं कथं स्यात्, कथम् अस्माभिः एतद् ज्ञातुं शक्यते यत् अयं कालः गृहनिर्माणाय शुभः इति तेषां समेषां शुभाशुभकालानामपि निर्धारणम्, अथ च खननं कस्याः दिशः आरभ्य करणीयः इति अस्यापि ज्ञानम् अस्मिन् पाठ्यांशे क्रियते। वास्तुपुरुषस्योत्पत्तिः। कस्यचित् वास्तुपुरुषस्योत्पत्तिः कस्यचिदपि वास्तुशास्त्रीयग्रन्थस्य आरम्भे वास्तुपुरुषोत्पत्तिप्रसङ्गः निरूपितो दृश्यते। वास्तुशास्त्रे तु वास्तुना एव निरूपणं क्रियते। सनातनपरम्परायां तु न केवलं जल, अग्नि, वायव्यादि सर्वेषु प्राकृतिकतत्त्वेषु देवत्वभावना क्रियते, अपि तु यथा दिशां देवताः कल्प्यन्ते तथैव कस्यचिदपि स्थानस्य, ग्रामस्य, नगरस्य वा देवता अपि स्वीक्रियन्ते। तामेव परम्पराम् अनुसृत्य वास्तुना अपि देवः स्वीकृतोऽस्ति। अत एव न केवलं वेदेषु, पुराणेषु च, अपि तु प्रायः समेषु वास्तुशास्त्रीयग्रन्थेष्वपि वास्तुदेवस्य, वास्तुपुरुषस्य वा उत्पत्तिप्रसङ्गः, तस्य देवैः नियमनं च निरूपितं दृश्यते। तथैव ग्रन्थेऽस्मिन्नपि आदौ वास्तुपुरुषोत्पत्तिः, देवानां तस्य विविधाङ्गेषु अधिग्रहणम् इत्यादि विषयाः वर्णिताः सन्ति। वास्तुपुरुषोत्पत्तिं निगदयन् विश्वकर्मा उवाच यत् पुरा त्रेतायुगे यासीन् महाभूतं व्यवस्थितं व्याप्तमानं शरीरेण सकलं भुवनं ततः दृष्ट्वा ते विस्मयन् देवा गताः सेन्द्राभयावृताः ततस्ते भयमापन्ना ब्रह्मणं शरणं ययुः। वास्तुपुरुषोत्पत्तिं वर्णयन् विश्वकर्मा अवादीत् यत् प्राचीनकाले त्रेतायुगे स्वविशालकाय शरीरेण सम्पूर्णं जगत् व्याप्यमानम् एकं महाभूतम् उत्पन्नं बभूव। तम् अतिबृहदाकारं प्राणिनं दृष्ट्वा देवा अपि सम्भ्रमाः भीताश्च ब्रह्माणं प्रति जग्मुः। ब्रह्मणा आज्ञप्तास्ते सर्वे देवा तं महाभूतम् अधोमुखं विनिक्षिप्य तस्योपरि स्थिता अभूवन्। तेषां देवानां तस्य शरीरे यत्र तत्र वासत्वात् एव अस्य पुरुषस्य वास्तुपुरुष इति संज्ञा अभिहिता। मा कुर्वन्तु भयं देवा विगृह्येतन्महाबलं निपात्याधोमुखं भूमौ निर्विशङ्का भविष्यथ। शरीरे देवानां स्थितिवशात् पीडितः वास्तुपुरुषः ब्रह्माणं प्रार्थयामास यत् अकारणमेव एते देवा मम शरीरमारुह्य किमर्थं मां पीडयन्ति इति। तस्य क्रन्दनं निशम्य ब्रह्मा तस्मै वास्तुपुरुषाय एवं वरम् अयच्छत्। वरं तस्मै ददौ प्रीतो ब्रह्मा लोकपितामहः। ग्रामे वा नगरे वापि, दुर्गे वा पत्तनेऽपि वा, प्रासादे वा प्रपायाञ्च जलोद्याने तथैव च यस्त्वां न पूजयेन्मर्त्यो मोहाद्वास्तु नरश्च भो। आश्रियं
मृत्युमाप्नोति विघ्नस्तस्य पदे पदे वास्तुपूजामकुर्वाणो तवाहारो भविष्यति। ग्रामे नगरे दुर्गे पत्तने व्यावसायिकनगरे प्रासादे सामान्यभवने वा प्रपायाम् अर्थात् पेयजलसंरक्षणस्थले जलाशये उद्याने वा निर्मितिकाले यः भवतः पूजां न करोति अर्थात् भवतः वास्तुपुरुषस्य पूजाम् अकृत्वैव यः एतेषां वास्तूनां निर्माणं करोति न केवलं तस्य जीवने पदे पदे विघ्नाः जायन्ते अपि तु सः निर्धनः एव म्रियते। एतादृशाः वास्तुपूजाम् अकुर्वाणो जनाः भवतः आहाररूपा भविष्यन्ति। प्रतिपदं क्लेशान् अवाप्य अन्ततः मृत्युमधिगच्छन्ति इत्यर्थः। चतुर्वर्णेभ्यः वासयोग्यभूमेः लक्षणम्। भूमिलक्षणं ब्रुवता विश्वकर्मणा भूमिश्चतुर्धा विभक्ता ब्राह्मणी क्षत्रिया वैश्या शूद्रा इति। वर्णानुपूर्वतः अर्थात् ब्राह्मण क्षत्रिय वैश्य शूद्रेति वर्णक्रमेण श्वेतवर्णीया भूमिः ब्राह्मणेभ्यः, रक्तवर्णीया क्षत्रियेभ्यः, पीतवर्णीया भूमिः वैश्येभ्यः एवं कृष्णवर्णीया भूमिः शूद्रेभ्यः प्रशस्ता भवति। वर्णानन्तरं गन्धवशात् ब्राह्मणादिभ्यः भूलक्षणमुच्यते। तदनुसारेण सुगन्धा भूः ब्राह्मणाय, रक्तगन्धा क्षत्रियाय, मधुगन्धा वैश्याय एवं मध्यगन्धयुक्ता भूमिः शूद्राय प्रशस्ता उच्यते। तदनु रसभेदात् भूमेः वर्गीकरणं क्रियते। यथा मधुरा भूमिः ब्राह्मणी, कषाया क्षत्रिया, अम्लरसोपेता वैश्या तथा तिक्ता भूमिः शूद्रा इति कथ्यते। एतदतिरिच्य अन्यान्यपि लक्षणानि विश्वकर्मा अब्रवीत् ब्राह्मणी इत्यादि भूमीनाम्। आकृतिवशात् भूमेः शुभाशुभत्वम्। इतः पूर्वं वर्णविशेषाय उपयुज्यमाण भूमेः वर्णनं कृतं। वर्गविशेषाय भूमेः चयनात् परं तस्याः भूमेः आकृतिवशात् शुभाशुभत्वं निरूप्यते। यथा ज्योतिषशास्त्रस्य अङ्गभूते सामुद्रिकशास्त्रे आकृतिस्वरूपवशात् शुभाशुभफलम् अनुमीयते तथैव वास्तुनोपि आकृतिवशात् शुभाशुभफलं वास्तुविद्भिः प्रतिपादितं। ग्रन्थेऽस्मिन् विश्वकर्मा आदौ शुभाकृतिवतीनां भूमीनां स्वरूपं लक्षणं च कथयति। तस्मिन्नेव क्रमे शुभाकारायाः भूमेः स्वरूपं लक्षणं च उच्यते। तद्यथा चतुरस्रा महाधान्या द्विपभा धानदायिनी सिंहाभा सगुणान् पुत्रान् वृषाभा वशुवृद्धिदा वृत्ता सद्वृत्तिभूमिः भद्रपीठनिभा तथा त्रिशूलरूपा वीराणाम् उत्पत्तिर्धानसौख्यदा लिङ्गाभा लिङ्गिनां श्रेष्ठा प्रासादध्वजसन्निभा पदोन्नतिं प्रकुरुते कुम्भाभा धानवर्धिनी इति। या भूमिः चतुरस्रा चतुर्भिर्भुजाभिर्निर्मिता तत्रापि विशिष्य वर्गाकारा स्यात् सा महाधान्या भवति। अर्थात् तत्र उषिते सति प्रचुरेण धान्यादिसस्येन सम्पन्नः गृहस्वामी भवति। द्विपभा हस्त्याकारा भूमिः धानदायिनी भवति। सिंहाकारा भूमिः सगुणान् पुत्रान् यच्छति। अर्थात् तत्र यदि वासः क्रियते तर्हि गृहस्वामिनः पुत्राः गुणयुक्ताः भवन्ति। वृषभाकारा गोमुखी वा भूमिः निवासाय अतिशुभप्रदा भवति। इयं पशुवृद्धिता भवति। अर्थात् तत्र निवासात् गृहस्वामी पशूनां वाहनानां वा सुखं लभते अथवा पश्वादीनां व्यवसायात् धनमर्जयति। वृत्ताकारा अथवा भद्रपीठाकारा भूमिः सद्वृत्तिं श्रेष्ठवृत्तिम् आजीविकां प्रददाति। त्रिशूलाकार भूमौ वासात् गृहस्वामी तस्य सन्ततयश्च वीराः साहसिकाश्च भवन्ति एवं स्वकीयपराक्रमेण धानं सुखं च अर्जयन्ति। लिङ्गाकारा भूमिः लिङ्गीभ्यः शैवेभ्यः अथवा सन्यासीभ्यः प्रशस्ता भवति। प्रासादध्वजाकारा भूमिः पदोन्नतिं कारयति। तत्र वासेन गृहस्वामी यथा भीप्सितं पदोन्नतिम् अर्जयति। कुम्भाकारा भूमिः गृहस्वामिनः धानं वर्धयति। अतः परम् अशुभाकृतियुतानां भूमीनां फलं पश्यामः। त्रिकोणाकार भूमौ निवासात् पुत्रसौख्यं नश्यति। शकटाकार भूमौ निवासः सुखं नश्यति। यथा कथञ्चित् दुःखेन पीडितो भवति। शूर्पाकारा व्यजनाकारा वा भूमिः धर्मस्य हानिं कुरुते। तत्रस्थाः जनाः कुमार्गगामिनो भवेयुः इति भावः। मुरुजाकारा मृदङ्गाकारा वा भूमिः वंशस्य हानिं जनयति। सर्पाकारा मण्डूकाकारा वा भूमिः मृत्युभयमुत्पादयति। पुत्रपौत्रं च नाशयति। गर्दभाकृतियुतायां भूमौ वासात् धानस्य हानिर्भवति। चिपिटाकारा अर्थात् चतुर्षु कोणेषु उन्नता तथा अवशिष्टे मध्यभागे निम्ना भूमिः
अथवा मुद्गराकारा भूमिः पौरुषहीनतां करोति। अर्थात् तत्र पुरुषाः न्यूना एव भवन्ति, कन्यासन्ततिरेव अधिका भवति। काकाकृतिवती उलूकाकारा भूमिर्वा दुःखं शोकं च प्रददाति। एतदतिरिच्य वराह उष्ट्र अज कृकलासप्रभृत्याकृतियुतायाः भूमेः अपि अशुभं फलं वक्ति विश्वकर्मा। अतः एतासु अशुभफलप्रदासु भूमिषु वासः न कर्तव्यः। वास्तुयोग्यभूमेः परीक्षणम्। गन्ध वर्ण आकृत्यादीन् आश्रित्य वासयोग्यभूमेः चयनं कृत्वा ततस्तस्याः परीक्षणं कार्यं। यत् सा भूमिः उत्तमा वर्तते अथवा मध्यमा उत अधमा। भुवः उत्तमत्वादिपरीक्षणम् एवं जगाद विश्वकर्मा। निखनेत हस्तमात्रेण पुनस्तेनैव शोधयेत्। पांसुनाधिकमध्योना श्रेष्ठा मध्याधमाक्रमात्। जलेनापूरयेच्छ्वभ्रं शीघ्रं गत्वा पदैश्यतं। तथैवागम्य वीक्षेत न हीनसलिलाशुभाः। अरत्निमात्रे श्वभ्रे वा ह्यनुलिप्ते च सर्वतः। घृतमां शरावस्थं कृत्वा वर्ति चतुष्टयं। ज्वालयेद्भूपरीक्षार्थं सम्पूर्णं सर्वदिङ्मुखं। दीप्ता पूर्वादिगृह्णीयात् वर्णानाम् आनुपूर्वशः। प्रथमं परीक्षणं। हस्तप्रमितं गभीरं विस्तृतं च एकं खातं कृत्वा पुनः खनितमृदा तत् खातं पूरणीयम्। पूर्णे सति यदि मृद् अवशिष्यते तर्हि सा भूमिः उत्तमा। यदि मृत् नावशिष्यते तर्हि समा। एवं यदि तेन खनितमृदा गर्तं न पूरितं भवेत् तर्हि सा भूमिः अधमा इत्युच्यते। द्वितीयं परीक्षणम्। एकं हस्तप्रमितं गर्तं जलेन पूरणीयं। पूरयित्वा तस्मात् गर्तात् शतपदानि गत्वा पुनः गर्तं प्रति प्रतिनिवर्तयेत्। यदि एतावता गमनागमकालेन पूरितं जलं न्यूनायते तर्हि सा भूमिः वास्तुनिर्माणाय न शुभावः। तृतीयं परीक्षणम्। अरत्निमात्रम् अर्थात् 1 फुट् मितं खातं कृत्वा तद्गोमयेन संलिप्य तस्मिन् खाते एकं शरावं घृतवर्तिचतुष्टययुतं न्यसेत्। ताः वर्तिकाश्च प्रज्वालयेत्। यदि पूर्वादिदिक्षु स्थापितास्ताः वर्तिकाः प्रज्वलन्ति तर्हि सा भूमिः उत्तमा ज्ञेया। तत्रापि पूर्वादिदिग्वशात् वर्तिका अधिकं कालं यावत् ज्वलति तदनुसारेण वर्णविशेषस्य वासाय सा भूमिः शुभा ज्ञेया। तत्र ऐन्द्री ब्राह्मणाय, दक्षिणा क्षत्रियाय, वारुणा वैश्याय एवं उत्तरा शूद्राय फलवती भवति। एतान् विधीन् हित्वा अन्येऽपि विधयः सन्ति भूपरीक्षणाय। तेषु अन्यतमो विधिः वर्तते हलाकृष्टे भूमौ बीजवपनात् भूपरीक्षणस्य। यदि भुवि उक्तानि बीजानि 3 दिनेषु प्ररोहन्ति तर्हि सा भूः उत्तमा। यदि 5 दिनेषु प्ररोहन्ति तर्हि मध्यमा, तथा 7 दिनात् परं यदि प्ररोहन्ति तर्हि सा भूमिः अधमा भवति। इत्थं निष्कर्षरूपेण क्लिष्टायां प्ररूढबीजायाम् अर्थात् उर्वरायां गोध्युषितायां भुवि वासः कार्यः। एतादृशी भूमिः भवनादिनिर्माणाय प्रयोक्तव्या। यतो हि तादृश्यां भूमौ वातावरणं शुभं, भूमिश्च उर्वरा भवति। किन्तु इयं भूमिः औद्योगिकभवननिर्माणाय, व्यावसायिकभवननिर्माणाय च न प्रयोक्तव्या। यतो हि तेषां निर्माणात् उर्वरितभूमेः प्रयोगाभावात् नाशः भवति, वातावरणं च प्रदूषितं भवति। गृहारम्भाय शुभाशुभकालनिर्णयः। यद्यपि विश्वकर्मप्रकाशादि वास्तुशास्त्रीयग्रन्थेषु भूपरीक्षणात् भूचयनाद्वा परं भूदिक्शुद्धिः वास्तुपूजनशिलान्यासादिविधयः निरूपिताः सन्ति, तथापि अत्र तेनैव क्रमेण विषयाणां निरूपणं न कृत्वा व्यावहारिकक्रमेण वास्तुविषयाः उपस्थाप्यन्ते। एतत् क्रमानुसारेण भूचयनात् परं भूस्वामी आदौ जिज्ञासते यत् कदा कस्मिन् मुहूर्ते गृहनिर्माणः आरम्भणीयः, येन सः सुखशान्तिसमृद्धिपूर्वकं तद्गृहस्य उपयोगं कुर्यात्। अतः अत्र गृहारम्भाय शुभाशुभस्य कालस्यैव निर्णयः क्रियते। यथा उपनयनविवाहादिसंस्काराः मानवजीवने अतिमहत्त्वपूर्णं स्थानं भजन्ते, तथैव गृहनिर्माणमपि शास्त्रेषु अतिमहत्त्वाधायिकार्यरूपेण प्रतिपादितमस्ति। अतः यथा यामित्रवे पापलग्नानि, पापनवांशादिवर्गाः, तिथिवारोत्था अशुभयोगाः, तिथिनक्षत्रजनिता कुयोगाः, वारनक्षत्रोद्भवा अशुभयोगाश्च वास्तुकर्मणि त्याज्याः भवन्ति। अवशिष्टास्ते सर्वेऽपि मुहूर्ताः ये विवाहसंस्कारे ग्रहणीयास्ते वास्तुकर्मणि गृहारम्भादिषु त्याज्याः भवन्ति। वृषवास्तुचक्रम्। सूर्याधिष्ठितनक्षत्रात् आरभ्य निर्मितं वृषवास्तुचक्रं गृहारम्भकाले निर्मीयते, यत् शुभाशुभफलं निर्दिशति। वृषवास्तुचक्रस्य निर्माणाय सूर्याधिष्ठितनक्षत्रात् आरभ्य
त्रीणि नक्षत्राणि वृषभस्य मस्तके, तस्मात् 4 नक्षत्राणि अग्रयोः पादयोः, तदनु 4 पृष्ठपादयोः, तस्मात् 3 पृष्ठे, 4 दक्षिणकुक्षौ, 3 पुच्छे, ततः 4 वामकुक्षौ एवं अन्त्यत्रीणि नक्षत्राणि मुखे स्थाप्यानि। वृषवास्तुचक्रे स्थापितानि 17 नक्षत्राणि यथा शीर्षाग्रपादयोः आहत्य 7 एवं पुच्छवामकुक्षिमुखेषु न्यस्तानि 10 नक्षत्राणि अशुभप्रदानि भवन्ति। वृषवास्तुचक्रे स्थापितानि 17 नक्षत्राणि यथा शीर्षाग्रपादयोः 7 एवं पुच्छवामकुक्षिमुखेषु न्यस्तानि 10 अशुभप्रदानि भवन्ति। वृषभस्य पश्चपादयोः पृष्ठे दक्षिणकुक्षौ च स्थितानि 11 नक्षत्राणि शुभावहानि भवन्ति। तत्र कीदृक् शुभफलं कथञ्च अशुभफलं लभ्यते इति प्रश्ने सति उच्यते यदि शीर्षस्थनक्षत्रेषु गृहारम्भः क्रियते तर्हि वासकाले अग्निदाहस्य भीतिर्भवेत्। अग्रपादे उद्वासनम् अर्थात् तद्गृहं त्यक्त्वा अन्यत्र वासः इति स्यात्। पश्चपादयोः स्थितनक्षत्रेषु गृहारम्भात् स्थिरता, पृष्ठस्थनक्षत्रेषु धनागम एवं दक्षिणकुक्षिस्थनक्षत्रेषु लाभो भवेत्। पुच्छस्थनक्षत्रेभ्यः स्वामिनाशः, वामकुक्षिगतनक्षत्रेषु दरिद्रता एवं मुखस्थनक्षत्रेषु गृहारम्भात् वासकाले पीडानुभूयते। गृहारम्भे लग्नशुद्धिः। गृहारम्भकालस्य विचारः न केवलं तिथि नक्षत्रादि विविधमुहूर्तैः क्रियते अपि तु तात्कालिकलग्नवशात् गृहारम्भकालिककुण्डल्यां विविधयोगवशाच्च शुभाशुभकालस्य निर्धारणं क्रियते। लग्नादिवशात् योग्यायोग्यकालस्य निर्धारणे सर्वादौ लग्नशुद्धिः विचार्यते। लग्नशुद्धिं प्रतिपादयन् विश्वकर्मा उवाच यत् चरलग्ने चरांशे च सर्वथा परिवर्जयेत् जन्मभाच्चोपचयभे लग्ने वर्गे तथैव च प्रारम्भणं प्रकुर्वीत नैधनं परिवर्जयेत् पापैस्तृषडायगतैः सौम्यैः केन्द्रत्रिकोणगैः निर्माणं कारयेद्धीमान् अष्टमस्थैः खलैर्मृतिः इति। गृहारम्भे चरलग्नं चरनवांशं च सर्वथा त्याज्यं भवति। गृहकर्तुः जन्मराशितः जन्मलग्नाद्वा उपचयस्थम् अर्थात् तृतीय षष्ठ दशम एकादशस्थं गृहारम्भकालिकलग्नं यदा स्यात् तदा गृहनिर्माणकार्यम् आरम्भणीयम्। अथ च जन्मलग्नात् जन्मराशितः गृहारम्भलग्नाच्च अष्टमे कोऽपि ग्रहः न स्यात्। विशिष्य पापग्रहस्तु कथमपि न स्यात्। शुभग्रहश्च केन्द्रगताः स्युः तर्हि गृहनिर्माणकार्यम् आरम्भणीयम्। यदि गृहारम्भकुण्डल्याम् अष्टमे पापग्रहाः स्युः तर्हि मृतिः अर्थात् गृहस्वामिनः शीघ्रमेव मृत्युर्भवति। सः गृहस्य सुखं न अश्नोति। एतदतिरिच्य विशिष्टाः योगाश्च विश्वकर्मणा प्रतिपादिताः येषु निर्मेयं गृहं दीर्घकालावधिकं भवेत् तेषु केचन अत्र उपस्थाप्यन्ते। शतवर्षायुषः गृहस्य योगः। कदा निर्माणात् गृहं 100 वर्षाणि यावत् तिष्ठति इति निरूपयन् विश्वकर्मा उवाच यत् गुरुर्लग्नेरविष्यष्ठे द्यूने सौम्ये सुखे सिते तृतीयस्थेर्कपुत्रे च तद्गृहं 100मायुषम् इति। गृहनिर्माणकाले गुरुः लग्ने, सूर्यः षष्ठे, बुधः सप्तमे, शुक्रश्च चतुर्थे एवं शनिः तृतीये स्यात् तर्हि गृहं 100आयुषं भवति। 100 वर्षाणि यावत् तद्गृहं तिष्ठति इत्यर्थः। 200 वर्षीयगृहस्य योगः। निर्माणात् 200 वर्षाणि यावत् गृहं कदा तिष्ठति इति इदं निरूपयितुं विश्वकर्मा प्रोवाच यत् लग्ने भृगौ पुत्रगेज्ये, षष्ठे भौमे तृतीयगे, रवौ यस्य गृहारम्भः स च तिष्ठेच्छतद्वयं, लग्नस्थौ गुरुशुक्रौ च रिपुराशिगते कुजे, सूर्ये लाभगते यस्य 200 तिष्ठति इति। यदा गृहारम्भलग्ने शुक्रः, पंचमे गुरुः, षष्ठे मङ्गलः, तृतीये सूर्यः स्यात् तदा गृहारम्भात् निर्मितं गृहं 200 वर्षाणि यावत् तिष्ठति, नष्टं न भवति इत्यर्थः। अथवा गृहारम्भलग्ने गुरुशुक्रौ स्यातां, मङ्गलः षष्ठस्थः, सूर्यश्च एकादशस्थो भवेत् तर्हि निर्मितं गृहं 200 वर्षीयं भविष्यति। सहस्रवर्षात्मकस्य गृहायुषः योगः। प्रायः देवप्रासादाः राजप्रासादाः वा 100 वर्षं यावत् तिष्ठन्ति। कदा भवनस्य निर्माणं भवेत् येन तत् 100 वर्षाणि यावत् विनष्टं न स्यात् इति जिज्ञासायां विश्वकर्मा काञ्चन योगान् उल्लिलेख। तद्यथा स्वोच्चस्थो वा भृगुर्लग्ने स्वोच्चे जीवे सुखस्थिते
सोच्चेल्लाभगते मंदे सहस्राणां समास्थितिः। अर्थात गृहारंभ लग्ने शुक्रः सोच्चस्थः स्वराशिस्थो वा भूत्वा तिष्ठेत अथवा गुरुः लग्ने स्वोच्चगतः स्वगृहस्थो भूत्वा स्थितो भवेत्। एवं शनिः एकादशे भावे स्वोच्चस्थे स्वगृहोपगते वा भवेत् तर्हि अस्मिन् काले गृहनिर्धारणारम्भात् गृहं चिरकालं सहस्रपरिमितवर्षाणि यावत् स्थायी भवति, न नश्यति इति भावः। केचन अशुभयोगाः। गृहनिर्माणकाले लग्नादिषु ग्रहाणां तात्कालिकस्थितिवशात् केचन अशुभयोगाश्च जायन्ते, येषु गृहनिर्माणात् अशुभत्वं विविधदुःखादिकम् अनुभूयते। अतः एतान् योगान् ज्ञात्वा ते गृहनिर्माणारम्भकाले यथाशक्यं वर्जनीयाः भवन्ति। यथा धननाशयोगः। विश्वकर्मा अमुं योगं वर्णयन् अवदत् यत् योगेऽस्मिन् यदि गृहनिर्माणकार्यम् आरभ्यते तर्हि गृहपतिनः धननाशो भवति। शत्रुक्षेत्रगतैः खेटैः नीचस्थैर्वा पराजितैः प्रारम्भे यस्य भवने लक्ष्मीस्तस्य विनश्यति। परहस्तगतगृहस्य योगः। गृहनिर्माणकाले कोऽपि जनस्तथा न चिन्तयति यत् इदं गृहं निर्माय कालान्तरे अन्यस्मै दास्यामि इति। सर्वे स्वपुत्रपौत्रादिकानां निवाससुखप्राप्तये एव गृहनिर्माणं कुर्वन्ति, किन्तु कदाचित् दौर्भाग्यात् निर्मितं भवनं ऋणमोचनाय अथवा अभीष्टकार्यसाधनाय उत अन्यकार्यार्थं स्वधनेन निर्मितस्य गृहस्य त्यागः करणीयो भवति। अथवा कौटुम्बिकः शत्रुः दुर्जनो वा गृहात् गृहस्वामिनं सपरिवारं निष्कास्य स्वाधिगतं करोति तद्गृहम्। तर्हि प्रश्न उदेति यत् कस्मिन् योगे एतादृशी अप्रियस्थितिः जायते। तदुत्तरयति विश्वकर्मा यत् एकोऽपि परभागस्थो दशमे सप्तमेऽपि वा वर्णाधिपे बलैर्हीने तद्गृहं परहस्तगम्। अर्थात् गृहनिर्माणकाले यदि एकोऽपि ग्रहः शत्रुनवांशस्थः सन् दशमे सप्तमे वा तिष्ठेत्, गृहकर्तुः ब्रह्मणादिवर्णस्याधिपतिः गुरुवादिग्रहः निर्बलो भवेत्, तर्हि गृहनिर्माणात् परं तद्गृहं परहस्तगतं भवति। अल्पकालिकगृहस्य योगः। कदाचित् किमपि गृहं निर्माणानन्तरम् अल्प एव काले विनश्यति, तस्य शीघ्रनष्टगृहस्य योगं प्रदर्शयन् विश्वकर्मा वक्ति यत् गृहनिर्माणलग्ने यदि क्षीणः निर्बलश्चन्द्रः भवेत् एवं मङ्गलः अष्टमे भवेत् तर्हि निर्मितं गृहं शीघ्रमेव क्षीणत्वं विनाशत्वम् उपयाति, नष्टो भवति इत्यर्थः। अग्निदाह पुत्रदाह योगः। कदाचित् निर्मितं गृहम् अग्निदाहेन नष्टो भवति। यदि गृहारम्भः पुष्य मघा पूफा मूल रेवत्यादिषु अन्यतमे नक्षत्रे मङ्गलवासरे क्रियते तदा निर्मितं गृहम् अग्निना दग्ध्वा नश्यते। किन्तु कदाचित् अग्निना दग्धे गृहे दौर्भाग्यातिशयात् गृहकर्तुः पुत्रस्यापि दहनेन मृत्युः भवति। अत्र एतादृश अतिसन्तापकारकः योगः अवश्यमेव त्याज्यः। तं योगं वर्णयन् विश्वकर्मा अब्रवीत् यत् कृत्तिका मघा पूषा पूफा हस्त पूर्वाषाढ़ रेवतीषु सप्तनक्षत्रेष्वन्यतमे नक्षत्रे यदि गृहनिर्माणं प्रारभ्यते तर्हि न केवलं निर्मितं गृहम् अग्निदाहेन नश्यति, अपि तु तस्मिन् निरुद्धः गृहकर्तुः पुत्रोऽपि दहनात् प्रणश्यति। एतदतिरिच्य मेष तुला धनुलग्नेषु गृहारम्भात् विलम्बेन गृहस्य निर्माणं भवति। वृष सिंह कुम्भलग्नेषु गृहारम्भात् गृहनिर्माणं सफलतामाप्नोति। मिथुन कन्या मीनलग्नेषु गृहनिर्माणेन धनलाभो भवति। कर्क वृश्चिक मकरलग्नेषु गृहारम्भात् गृहकर्तुः हानिः जायते। ग्रन्थेऽस्मिन् न केवलं गृहारम्भकालिकलग्नानां विशिष्टयोगानां च शुभाशुभफलं निरूपितं दृश्यते, अपि तु गृहारम्भकालिककुण्डल्यां प्रत्येकस्मिन् भावे सूर्यादिग्रहाणां स्थितिवशात् दिङ्मात्रेण शुभाशुभफलं विहितमस्ति। तत्सर्वं फलं संक्षिप्ततया एकस्मिन् चक्रे प्रदर्श्यते, येन सरलतया तज्ज्ञानं सम्भवेत्। गृहारम्भे चान्द्रमासानां फलम्। चैत्रे यो जनः नवीनं गृहं कारयेत् सः रोगी भवति। वैशाखमासे यदि नूतनं भवनं कारयेत् तर्हि धनरत्नानि प्राप्नोति। ज्येष्ठमासे गृहकर्तुः मृत्युः भवति। आषाढमासे गृहनिर्माणात् भृत्यस्य सेवकस्य रत्नानां च हानिः भवति। श्रावणमासे गृहारम्भात् मित्रलाभः एवं भाद्रपदे हानिः भवति। आश्विने युद्धं तथा कार्तिके नवं गृहं धनधान्यकं भवति। मार्गशीर्षे गृहारम्भात् धनवृद्धिर्भवति। पौषमासे चौरेभ्यः भयं भवति। माघमासे गृहारम्भात् अग्निभयम् एवं फाल्गुने लक्ष्मीवृद्धिः अर्थात् धनवृद्धिः भवेत्। गृहनिर्माणे सौरमासानां फलम्।
चान्द्रमासेषु गृहारम्भस्य यत् फलं तत्तु भवता इतः पूर्वम् अधीतं। सम्प्रति सौरमासेषु गृहारम्भस्य किं फलं भवति तदपि विश्वकर्मणा विस्तरेण विचारितं। तन्मते यदि मेषसौरमासे गृहारम्भो विधीयते तर्हि शुभफलं प्राप्नोति गृहकर्ता। वृषस्थे सूर्ये गृहारम्भात् धनवृद्धिः, मिथुने गृहारम्भात् मृत्युः अथवा मृत्युतुल्यं कष्टं, कर्के गृहारम्भात् शुभफलं भवति। सिंहगतेर्के यदि गृहारम्भः क्रियते तर्हि भृत्यसुखं लभते। कन्यास्थः सूर्यः रोगं प्रददाति, तथा तुलायां सूर्ये सति गृहारम्भात् सुखं वर्धते। वृश्चिके सौरमासे गृहारम्भात् धनधान्यवृद्धिर्भवति। एवं धनुषि सौरमासे महाहानिर्जायते। यदि मकरराशौ गृहारम्भः क्रियते तर्हि धनलाभो भवति। यदि कुम्भेर्के गृहारम्भः स्यात् तर्हि रत्नलाभः भवति। एवं यदि मीनगतेर्के गृहस्य निर्माणम् आरभते तर्हि गृहकर्ता दुःस्वप्नेन पीडितो भवेत्। इत्थं द्विस्वभावराशिषु मिथुन, कन्या, धनु, मीनेषु अन्यतमे गते सूर्ये यदि गृहारम्भो विधीयते तर्हि गृहकर्ता अशुभफलानि विन्दति। गृहारम्भे शुभाशुभशकुनानि। एतावता अस्माभिः गृहारम्भकालस्य शुभाशुभत्वं विवेचितम्। अर्थात् कदा कस्मिन् नक्षत्रे, वारे, तिथौ, योगे, लग्ने वा गृहारम्भः विधेयः। तस्य कालस्य निश्चयानन्तरं तस्मिन् काले गृहारम्भकार्ये प्रवर्तनात् प्राक् यानि शुभाशुभानि शकुनानि तेषां विचारः अत्र क्रियते। शकुनानि वस्तुतः प्रकृतिवशात् आपाततः वा भवन्ति, यानि कार्यविशेषे प्रवर्तयितुं मनः प्रेरयन्ति, उद्वेजयन्ति वा। एतेषु कानिचन शुभानि शुभफलप्रदानि एवं कानिचन अशुभफलदानि भवन्ति। अत्र आदौ शुभशकुनानि कथ्यन्ते। तद् यथा श्रवणात् दर्शनाद्वा एतानि शुभावहानि शुभफलप्रदानि शकुनानि भवन्ति। पुण्याः वाचनं, स्वस्तिमन्त्राणि, शङ्खध्वनिः, वेदाध्ययनं, जलपूर्णकलशः, ब्राह्मणः प्रभृतिवाद्ययन्त्राणि, पटहस्य वाद्ययन्त्रविशेषस्य ध्वनिः, मृदङ्गसदृश, डिण्डिम, ढक्का, तबला प्रभृति वाद्ययन्त्राणां ध्वनिः, पुत्रान्विता स्त्री, गुरवः, सुधौताम्बरवासकरी अर्थात् शुक्लवस्त्रान्विता कन्या, रसयुक्ताः सुरभिसुगन्धिताः भूमिः, पुष्पाणि, चामीकरम् अर्थात् सुवर्णं, रजतं, मौक्तिकं, प्रवालम् एतत्सदृशानि अन्ये बहुमूल्यधातवः, भक्ष्याणि, व्यञ्जनानि एतेषां दर्शनं ध्वनेः श्रवणं वा शुभशकुनरूपेण परिगण्यते। फलतः शुभफलप्रदम् इति उच्यते शकुनविद्भिः। सम्प्रति अशुभशकुनानि उच्यन्ते येषां दर्शनेन श्रवणेन वा अशुभफलं भवति। तानि अशुभशकुनानि विश्वकर्मा एवं जगाद। दुर्वाणी शत्रुवाणी च मद्यं चर्मास्थिरेव च तृणं तुषं तथा सर्प चर्मं चाकारमेव च कार्पासलवणं पङ्कं क्लीबत्तैलौषधानि च पुरीशं कृष्णधान्यानि व्याधिताभ्यक्तमेव च इति। एतदतिरिच्य अन्यानि अपि शुभाशुभशकुनानि विश्वकर्मणा ग्रन्थेऽस्मिन् प्रदत्तानि सन्ति, येषाम् अत्र विस्तरभयात् निरूपणं न क्रियते। एतावता कालस्य शुभाशुभशकुनस्य ज्ञानं कृतम्। सम्प्रति राहोः मुखादिज्ञानं। कस्याः दिश आरभ्य गृहनिर्माणाय उत्खननम् आरम्भणीयम् इति प्रश्नः मनसि उदेति। वास्तुपुरुषोऽयं सर्पाकारः सन् भुवि स्थितो वर्तत इति कल्पनया तस्य मुखपृष्ठपुच्छानां स्थितिरवगन्तव्या। यतोहि एतज्ज्ञानाभावे वास्तुपुरुषस्य अङ्गविशेषे खननप्रहारस्य आशङ्का स्यात्, यस्य दुष्फलानि उक्तानि सन्ति। तर्हि अस्यां स्थितौ खननं कस्मात् स्थानात् आरम्भणीयम् इति प्रश्ने सति विश्वकर्मा सूर्यसङ्क्रान्तिमाश्रित्य वास्तुविशेषाय राहोः मुखादिदिश एवं अब्रवीत्। त्रिषु च मासेषु भाद्रपदादिषु चक्रमात् यद्दिङ्मुखो वास्तुनरः तन्मुखं सदनं मुखम् अन्यदिङ्मुखगेहन्तु दुःखशोकभयप्रदम् इति। भाद्रपदमासादारभ्य अर्थात् यदा सूर्यः सिंहराशौ प्रविशति ततः आरभ्य त्रिषु मासेषु वास्तुनरः यद्दिङ्मुखः अर्थात् यस्याः दिशः तन्मुखं तस्य वास्तुपुरुषस्य मुखं भवेत् तद्दिशि सदनं मुखम् अर्थात् गृहस्य वास्तोर्वा मुखं प्रवेशद्वारं भवेत्। यदि तु अन्यदिङ्मुखगेहं स्यात् तर्हि तत् दुःखशोकभयप्रदं भवेत्।
तर्हि सिंहसङ्क्रान्तिमारभ्य कस्यां दिशि वास्तुनरस्य सर्पाकारस्य राहोर्वा मुखं भवेत् इति प्रश्ने सति उच्यते यत् भिन्नभिन्नवास्तुनिर्माणाय तस्य राहुमुखस्य भिन्नमासमाश्रित्य गणना आरभ्यते। तद्यथा वेदीनिर्माणाय वृषसङ्क्रान्तेरारभ्य राहुमुखस्य दिङ्निर्धारणं मकरादिजं मकरसङ्क्रान्तिमारभ्य क्रियते। नागः अर्थात् राहुः पूर्वादिदिशः आरभ्य त्रिभिस्त्रिभिः भाद्रपदादिमासैः भवति। तदेव अग्रे वक्ति विश्वकर्मा। ईशानः कालसर्पः संहारेण प्रसर्पति विदिक्षु शेषवास्तोश्च मुखं त्याज्यं चतुर्थकम् इति निष्कर्षः। पुरा त्रेतायुगे यन् महाभूतम् असुरं जनयामास तामेव निगृह्य अधोमुखं विनिक्षिप्य तस्मिन् देवाः अधिरूढा अभूवन्। स एव असुरः ब्रह्मणा वरं लब्ध्वा वास्तुपुरुष इति नाम्ना प्रथितः पूजितश्च जातः। वास्तुनिर्माणाय आधारभूता भूमिरेव। तस्य चयनं विविध वर्ण आकृति गन्धादिवशात् करणीयः भवति। तत्रापि वर्गाकारा वृषभाकारा चतुरस्राकारा भूमिः धनधान्यप्रदा शुभफलता भवति। एवं त्रिकोणाकारा शूर्पाकारा शकटाकारा वा भूमिः अशुभप्रदा भवति। इत्थं भूमेः चयनं विधाय तस्याः प्राशस्त्य निर्णयः विधेयः। तदर्थं विविधानि परीक्षणानि भवता पाठ्यांशेऽस्मिन् अधिगतानि। यतो हि शुभकाले गृहनिर्माणात् एव तत्र चिरकालं यावत् सुखावाप्तिः कर्तुं शक्यते। यतो हि शुभकाले गृहारम्भे विहिते सति तस्मिन् निर्मिते गृहे अधिककालं यावत् चिरकालं यावत् उषितुं शक्यते। अतः तस्य शुभाशुभकालस्य निर्णयोऽपि विधेयः। तत्र मृदुध्रुवनक्षत्राणि सौम्यवाराः द्वितीया तृतीया पञ्चमी प्रभृति तिथयः प्रशस्ताः सन्ति। यामित्र वेद कर्तरी प्रभृति दोषाः गृहारम्भकाले वर्जनीयाः। गृहारम्भकालिककुण्डलीमाश्रित्य चिरस्थायी गृहायोगस्य आशुविनाशी गृहायोगस्य च निर्णयः विधीयते। अतः गृहारम्भकालिककुण्डलीम् आश्रित्यैव आशुविनाशी गृहयोगानां चिरस्थायी गृहयोगानां वा ज्ञानं कर्तुं शक्यते। एतेषां शुभाशुभकालज्ञानानन्तरं कस्यां दिशि खननम् आरम्भणीयम् इत्यस्यापि ज्ञानं राहोः मुखज्ञानवशात् भवति। इत्थं पाठ्यांशेऽस्मिन् वास्तुपुरुषोत्पत्तिं शुभाशुभभूमेः निर्णयः अथ च गृहारम्भे शुभाशुभकालदिशश्च निर्धारणम् अस्माभिः कृतम् अधीतञ्च इति शम्। धन्यवादः।